रत्नसानुशरासनम् रजताद्रिश्रृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरम् अच्युतानन सायकम् क्षिप्रदग्धपुरत्रयम् त्रिदिवालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पदग्धपदाम्बुजद्वयशोभितम् भाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरम् भवनाशनम् भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मुख्यचर्मकृतोत्तरीय मनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रि सरोरुहम् देवसिन्धुतरङ्गशीकर सिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः राजसखं भगाक्षकरं भुजङ्गविभूषणं शैलराजसुता परिष्कृत चारुवाम कळेबरं क्षेलनीलगलं परश्वथधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकम् आश्रितामर पादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणाम् अखिलापदामपहारिणम् दक्षयज्ञविनाशनम् त्रिगुणात्मकम् त्रिविलोचनम् भुक्तिमुक्तिफलप्रदम् सकलाखसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः वत्सलम् अर्चितम् निधिमक्षयम् हरिदम्बरम् सर्वभूतपतिम् परात्परम् अप्रमेयम् अनुत्तमम् सोमवारिन भो हुताशन सोमपानिलकाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालन तत्परं संहरन्तमपि प्रपञ्चम् अशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्यु
यजुभीतमृकण्डसूनु कृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगिताम् अखिलार्थसम्पदम् आदरात् चन्द्रशेखर एव तस्य ददाति मुक्तिम् यत्रतः चन्द्रशेखर एव तस्य ददाति मुक्तिम् यत्नतः चन्द्रशेखर एव तस्य ददाति मुक्तिम् यत्नतः